यायजूकस्वरूपिणी यन्त्राराध्या यन्त्रमध्या यन्त्रकर्तृप्रियङ्करी यन्त्रारूढा यन्त्रपूज्या योगिध्यानपरायणा यजनीया यमस्तुत्या योगयुक्ता यशस्करी योगबद्धायति स्तुत्या योगज्ञा योगनायकी योगिज्ञानप्रदा यक्षी यमबाधा विनाशिनी योगिकाम्यप्रदात्री च योगिमोक्षप्रदायिनी। इति नाम्नां सरस्वत्याः सहस्रं समुदीरितं मन्त्रात्मकं महागोप्यं महासारस्वतप्रदम्। यः पठेत् शृणुयाद् भक्त्या त्रिकालं साधकः पुमान् सर्वविद्यानिधिः।